पात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयन्नमामि तम् स्वधर्मज्ञानवैराग्यसाध्यभक्तेकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः मध्यमे ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्के न चोदिते मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये कर्मधीर्भक्तिरित्यादि पूर्वशेषो ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलं पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि यति परिबृढो यद्गीतानामदर्शयदञ्जसा निगमपरिषन्नेदीयां सन्निरामयमाशयम् जननपदवी यातायातश्च यातायातश्रमापहरां धियं जनयतु समे देवः श्रीमान् धनञ्जयसारथिः अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलमलमतिमात्रत्रासचिन्ताविषादैः उपनिषदमुदारामुद्वमन् पाण्डवार्थं शरणमुपगतान्नस्त्रायते शार्ङ्गधन्वा सन्तः सारनिहश्चित्ततमः प्रमथिनीमिमां भजन्तु भगवद्गीता भाष्यतात्पर्यचन्द्रिकाम् श्रीमद्भगवद्गीतां व्याचिख्यासुः अविघ्नपूरणप्रचयगमनार्थं परमाचार्यस्य सङ्ग्रहश्लोकनिर्माणमुखेन तदर्थोपदेष्टृतां तदनुवृत्तेः स्वाचार्यस्य सम्प्रीणनताम् अपि अनुसन्दधानः परमाचार्यभजनरूपं मङ्गलमाचरति यत्पदाम्भोरुहत्येदा इत्यादि यत्पदाम्भोरुहत्या यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयन्नमामि तम्। श्रीमद्गीताभाष्ये भगवद्रामानुजाचार्याः आचार्यध्यानपूर्वकमङ्गलम् आचरन्ते। मङ्गलाचरणम् आचार्यभजनरूपमाचरति। भगवद्ध्यानं बहुत्र श्रुतं कृतज्ञताप्रदर्शनार्थम् आचार्यवन्दनमपि बहुत्र श्रुतं परन्तु अत्र आचार्यचरणं वर्णमेव परमपुरुषार्थरूपं
परमपुरुषार्थरूपमोक्षसाधकम् इति मत्वा आचार्यचरणनलिनग्रहणमेव मङ्गलरूपं भवति इति च आचार्यप्रपदनं भगवत्प्रपदनादपि उत्कृष्टं प्रपदनम् इत्येतत् ज्ञापयितुमिव आचार्यवन्दनरूपमेव मङ्गलम् आचरति आदौ यत्पदाम्भोरुहध्यान इत्यादिना इति। किमुद्दिश्य आरब्धं मे कर्म निर्विघ्नं समाप्तिं गच्छेत् इति संकल्प्य खलु निर्विघ्नेन परिसमाप्तिः आचार्यकरुणया एव भवति, आचार्यानुग्रहेणैव भवति। अतः आरब्धं कर्म किं? श्रीमद्भगवद्गीतायाः व्याख्यानं, भाष्यं, गीतां सुगीताम् इमां गीतां भगवद्वाणी विलासरूपां व्याख्यातुमिच्छुः व्याचिख्यासुः। तस्य व्याख्यानं कर्तुम् इच्छन्ति भगवद्रामानुजाचार्याः। तदेव आरब्धं कर्म। भगवद्गीता भाष्यम् आरब्धं कर्म, भाष्य आरचनम्। तत्कर्म समाप्तिं गच्छेत्, निर्विघ्नेन समाप्तिं गच्छेत्। अविघ्न परिपूर्ण प्रचय गमनार्थम निर्विघ्नेन पूर्तिं गच्छेत्, पूर्णरूपेण पूर्तिं गच्छेत्। अतिशायितरूपेण पूर्तिः भवेत्, परिसमाप्तिः भवेत्। यथा पूर्वाचार्यैः सर्वैः अपि मनसि विभावितं तथा पूर्तिं गच्छेत्। इदानीन्तनकालवत् पूर्वाचार्याः ग्रन्थनिर्माणादिकं यथेष्टं न कुर्वन्तः आसन्। इदानीं तु किमपि पदव्यादिकम् अवाप्तव्यमिति दृष्ट्या वा लोके प्रचारादिकम् अवाप्तव्यमिति धिया वा ग्रन्थरचनादिकं कुर्वन्ति इदानीन्तनाः। परन्तु प्राचीने काले एवं नासीत्। तादृशग्रन्थरचनायै अपि पूर्वजानां बहूनां सम्मतिः, आदेशः, अनुग्रहः, संकेतः, सूचनादिकं निखिलमपि अपेक्षितमासीत्। यावता तादृशसूचनादिकं पूर्वाचार्याणां भगवद्भागवतोत्तमानां च अनुग्रहादिकं न लभ्यते तावत्पर्यन्तम् एकम् अक्षरमपि न लिखन्ति स्म। पूर्वाचार्याणाम् आदेशः अभूत्, अनुग्रहः अभूत्, परन्तु अनुग्रह पुरस्सरम् आरब्धम् एतत् कर्म पूर्णं गच्छेत् खलु, तत् पूर्वाचार्याणाम् अनुग्रहेणैव भवति, मार्गान्तरं नास्ति।
आचार्य प्रपत्तिः आचार्य शरणागतिः भगवच्छरणागत्यपेक्षयापि उत्कृष्टा। आचार्य शरणागतिं भगवानपि अत्यन्तम् उत्कृष्टम् इत्येवं रूपेण भावयति इति च संप्रदाये अन्तरङ्गगोष्ठीनिष्ठः समयः। अतः भगवद्रामानुजाचार्याः तत् अस्मत्कृते अनुग्रहपुरस्सरं सूचयन्तः सन्तः दर्शयन्तः सन्तः स्वस्य परमाचार्यस्य अनुध्यानमेव कुर्वन्ति निर्विघ्नेन परिसमाप्त्यर्थम् अविघ्न परिपूर्ण प्रचयगमनार्थम्। अतिशायितरूपेण एतस्य ग्रन्थस्य गतिः भवेत्, परिपूर्त्युद्देशेन गतिः भवेत्, पूर्णतां गच्छेत्। सामान्यरूपेण व्याख्यानपरिपूर्त्यादिकं बहवः कर्तुं शक्नुवन्ति, परन्तु अतिशायितरूपेण पूर्वाचार्यसम्मतिपुरस्सरं तैः प्रतिपादिततत्त्वविन्यासात् ईषदपि इतस्ततः न गच्छेत्। तथा व्याख्यानस्य गमनं भवेत्। अतः येषाम् आदेशसूचनादिकम् अवाप्य अनुग्रहादिकम् आशीर्वादादिकं च अवाप्य ग्रन्थरचनायां निरताः सन्ति, तेषामेव चरणकमलग्रहणपुरस्सरं प्रार्थनां कुर्वन्ति। परमाचार्यस्य संग्रहश्लोकनिर्माणमुखेन परमाचार्यस्य वाणीविलासो यो वर्तते तदनुगुणरूपेणैव मया इदं भाष्यं विस्तारणीयम्। तद्विरुद्धम् ईषदपि इतस्ततः न गच्छेत्। मनसि कदाचित् न अवधारितम् इति दृष्ट्यापि इतस्ततः न गच्छेत्। तथा तेषां वाग्विन्यासः मनसि पूर्णरूपेण अवधारितो भवेत्। अतः तत्र तेषामेव अनुग्रहः अपेक्षितः। संग्रहश्लोकनिर्माणमुखेन तदर्थ उपदेशः तैः कृतः खलु। नाम गीतार्थसंग्रहश्लोकनिर्माणमुखेन गीतार्थः श्लोकबद्धरूपेण परमाचार्यैः सङ्गृहीतः। तदर्थमेव श्लोकनिर्माणं कृतम्। विनिर्माय अस्मद् मनसि वारं वारं तदर्थानुसन्धानं स्फुटरूपेण भवेत्। अतः छन्दोबद्धमपि अकारयन्। श्लोकनिर्माणमुखेन तदर्थोपदेशः तैः कृतः एव। तदर्थोपदेशः तैः श्लोकनिर्माणमुखेन न कृतश्चेत् एतादृशः अर्थविशेषः अस्मन्मनसि नागच्छेदेव। तेषां परमानुग्रहेणैव एतदभूत्।
अतः तदनुसृत्यैव व्याख्यानं गच्छेत्, व्याख्यानिर्माणं भवेत्। तदनुसृत्यैव व्याख्यानं तदनुग्रहेण विना न भवति। परमाचार्य वाग्विलासमनुसृत्यैव व्याख्यानम् इतः परं कर्तव्यं, तर्हि तदर्थं तदाचार्यस्य परमाचार्यस्यैव परमानुग्रहः अपेक्षितः। यदि एते परमाचार्याः पूर्णरूपेण परिसङ्कल्प्य अस्मत्कृते एतद्वाग्विलासस्य अर्थानुसन्धानं कारयन्ति, तदानीमेव वयं कर्तुं शक्नुमः। तदर्थं तेषामेव अनुग्रहः अपेक्षितः। अतः स्वाचार्यस्य सम्प्रीणनतामपि अनुसन्दधानः। सः आचार्यः सुप्रीतः सुप्रसन्नः वरदः भूत्वा अस्मत्कृते तम् अर्थं स्वेन यत् निर्मथनं कृत्वा निर्धारितं तत्तादृश अर्थविशेषः परिस्फुटितः भवेत्। तदनुग्रहेणैव भवति, तत्सम्प्रीणनेनैव भवति। अतः तन्मनसि निधाय परमाचार्यस्य भजनरूपं मङ्गलमाचरति। परमाचार्यस्य यामुनाचार्यस्य भजनरूपं ध्यानरूपं प्रार्थनारूपं मङ्गलम् आचरति। यत्पदाम्भोरुहध्यान इत्यादि। अहं तं यामुने यन्नमामि। यत्तदोर्नित्यसम्बन्धः इति नियमः। तम् इत्युक्तं चेत् पूर्वं कुत्रापि यमिति भवेत्। कं यं तम् इति वक्तव्यम्। तदानीं यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः अहं वस्तुतामुपयातः तं यामुनेयं नमामि। अहं वस्तुतामुपयातः, मम वस्तुता तदानीमेव भवति यदा च मयि विद्यमानाः दोषाः अपहृताः भवन्ति। मयि दोषाः तदानीमेव अपहृताः भवन्ति यदा च अहं परमाचार्यस्य तस्य यामुनाचार्यस्य पदाम्भोरुहध्यानं करोमि। तस्य प्रणामं कृत्वा तदाशीर्वादमवाप्य यदि अहं तदीयवचो विलासस्य चिन्तनादिकं कृत्वा अनुसन्धानं कृत्वा शास्त्रपठनादिकं करोमि, तदानीमेव मत्कृते तदीयाः अर्थाः, तैः उल्लिखिताः अर्थाः, प्रामाणिकाः अर्थाः प्रकाशन्ते। प्रामाणिक अर्थप्रकाशनेन अप्रामाणिकाः अर्थाः अपगच्छन्ति, अविद्याः निर्गच्छन्ति, अज्ञानमपगच्छति, प्रारब्धकर्मादिकं पापादिकम् अपगच्छति।
प्रारब्ध कर्मादिकं पापादिकं यावता न अपगच्छति विध्वस्त कल्मषः अहं यावता न भवामि तावता स्फुटरूपेण वस्तुत्वस्य अनुसन्धानं न भवति। कल्मष अपहरणमभवत्, अहं तदनन्तरं किञ्चित् वस्तु अभवं, यतोहि प्रामाणिक अर्थानुसन्धानं कर्तुं शक्तः अभवम्। अतः यत् तं नमामि इत्यस्ति चेत् यदपि स्यात् यत् तदोर्नित्यसम्बन्धः, यच्छब्दः तच्छब्दः अनयोः नित्यसम्बन्धः वर्तते। यदस्ति चेत् तद्भवेत्, तदस्ति चेत् यद्भवेत्। कदाचित् यद्वा तद्वा नास्ति चेत् तस्य अनुसन्धानं वा कर्तव्यमेव भवति, अन्यथा वाक्यार्थः पूर्णरूपेण अवगतः एव न भवति, अनुसन्धानार्हः न भवति। अतः दर्शयन्ति यत् यच्छब्देन सर्वोत्तराचार्यगुणपौष्कल्यहेतुकां प्रसिद्धिं सूचयति। किञ्च यच्छब्देन तच्छब्दस्य तच्छब्दः अस्ति, अतः यच्छब्दः अपि भवेत्। किञ्च यदिदं ध्यानम् आचार्यस्य ध्यानं, यदिदं ध्यानं कल्मष अपहननाय भवति, आचार्यचरणवरणध्यानं चरणाम्भुरोहध्यानं कल्मष अपहाराय भवत्येव इत्यत्र संशयः एव नास्ति, सर्वे तज्जानन्ति इत्यर्थः। सा प्रसिद्धा, यस्य ध्यानेन कल्मष अपहरणं भवति तत्तु प्रसिद्धमेव खलु। यत् प्रसिद्धम् आचार्य पदाम्भोरुह ध्यानेन कल्मष विनाशः भवति इति तत् इत्यर्थः। नाम एषः अंशः प्रथितः, सुप्रथितः, प्रसिद्धिं गतः। केवलं वयमेव इति न, अन्यसम्प्रदायस्थाः, अन्यदर्शनस्थाः, अन्यान्यदेशस्थाः, अन्यान्यविभागस्थाः सर्वेपि एतद्विषये सहमताः, समानम् अभिप्रायं धारयन्ति। सर्वेपि एतत् अङ्गीकुर्वन्त्येव। किमिति? आचार्यवन्दनस्य, आचार्यध्यानेन कल्मषाः अपगताः भवन्ति, आचार्यचरणनलिनग्रहणेन पापानि मुक्तानि भवन्ति, विध्वस्तानि भवन्ति। तत्तु प्रसिद्धमेव खलु। अतः यच्छब्दः प्रोक्तः। यदिदं प्रसिद्धम् आचार्यचरण अम्बुजग्रहणेन कल्मषविनाशः, तत्तादृशमेव आचार्यचरणनलिनग्रहणम् आचार्यैः भगवद्रामानुजाचार्यैः स्वकीयवस्तुत्वप्राप्त्यर्थं, स्वकीयकल्मष अपहननार्थं, पापविमोकार्थं, विघ्नविनाशार्थम् अनुसन्धानं कृतम्।
सर्वोत्तराचार्य गुणपौष्कल्य हेतुकां प्रसिद्धिं सूचयति। सर्वेपि ये परम आचार्याः वर्तन्ते तेषां सर्वेषाम् आचार्याणाम् अपेक्षया एतस्य आचार्यस्य भाग्यविलासः एव अस्मत्कृते एतद् दर्शनस्य कृते पथप्रदर्शकं मार्गदर्शकम्। अतः ये परं यामुनार्यानन्तरिकाः आचार्याः वर्तन्ते तेषां सर्वेषाम् अपेक्षया एतेषु यामुनाचार्येषु गुणपुष्कलता अधिकाधिकगुणविशेषः मच मोर क्वालिटीस् गुणपौष्कल्यं पुष्कलाः गुणाः वर्तन्ते। अतएव एते संप्रदाये प्रसिद्धिं गताः। सिद्धित्रयद्वारा स्तोत्ररत्नद्वारा गीतार्थसंग्रहद्वारा च स्वकीय साक्षात् जीवनद्वारा अपि एते प्रसिद्धिं गताः। आळवन्दार् इत्येवं रूपेण योऽयं प्रसिद्धः यामुनाचार्यः तस्य जीवनगाथां को वा न जानाति, तदीयं माहात्म्यं को वा न जानाति, तदीयजीवनवृत्तमाहात्म्यादिना तद्गतगुणपुष्कलता या वर्तते तदाधारेणैव एते प्रसिद्धिं गताः। अतः सर्वेऽपि एनम् आचार्यं परमाचार्यं यामुनाचार्यं जानन्त्येव सम्प्रदायस्थाः सर्वेऽपि। दार्शनिकक्षेत्रस्थाः अपि सर्वेऽपि एनं जानन्त्येव। एवं प्रसिद्धिं गताः स्वकीयगुणपौष्कल्येन ये परं यामुनाचार्याः तदीयचरणाम्भोरुहध्यानेन अहं वस्तुतामुपगतः। ध्यानेन कल्मषः अपगतः, अतः वस्तुत्वं प्राप्तः। तेषां वाणीविलासस्य अनुग्रहादिकं न भवति चेत् वयं संप्रदायानुगुणं भगवन्तम् आराधयितुमपि योग्याः न भवामः। तत्तादृश दासानुदासभावपुरस्सरं भगवत्कैङ्कर्यादिषु अस्मत्कृते रतिरपि न भवति। अतएव स्तोत्राणां मध्ये रत्नप्रायस्यास्य स्तोत्ररत्नस्य आळवन्दार् स्तोत्रस्य अनुसन्धानं दिनं प्रति कर्तव्यम् इत्येवं रूपेण संप्रदाये आगतः। तत्तादृशम् आचरणवैभवादिकं भगवत्पादैः रामानुजाचार्यैः बहुत्र दिव्यदेशादिषु ख्यापितम्। दार्शनिकैः सर्वैः वेदान्त अध्येतृभिः सर्वैः शारीरकसूत्रभाष्याद्यनुसन्धानं गीताभाष्याद्यनुसन्धानम् उपनिषद्भाष्याद्यनुसन्धानं च ये कुर्वन्ति तैः सर्वैरपि प्रत्यहं गीता कदाचित् अनुसन्धानार्हा न भवति चेदपि गीतार्थसंग्रह अनुसन्धानं तु कर्तव्यमेव।
भगवद् भागवत कैंकर्यादिषु ये परं निरता भवन्ति तैः सर्वैरपि आबालवृद्धैः प्रत्यहं स्तोत्ररत्नमनुसन्धेयमेव। स्तोत्ररत्न अनुसन्धानं नास्ति चेत् सः कदापि भगवदाराधनार्थं योग्य एव न भवति। अतएव न्यूनान्यूनं श्लोकचतुष्टयं श्लोकपञ्चकं वा अनुसन्धाय श्लोकत्रयं वा अनुसन्धाय एव भगवदाराधनस्यापि आरम्भः कार्यः इति अर्चकानाम् आराधकानां कृते च आदेशः। सः परम्परायां पूर्णरूपेण समागतः। न धर्मनिष्ठोऽस्मि न चात्मवेदी इत्याद्यनुसन्धानपुरस्सरं भगवतः स्वरूपं गुणाः वैभवादिकं वाङ्मनो अगोचरम् इत्येवं रूपेण विज्ञाय तदनुसन्धानं कृत्वा एव आराधनादिकं विधातव्यम्। अहं सर्वथा आराधनार्थं योग्य एव न, तथापि पूर्वाचार्याणाम् अनुग्रहेण अहमेतत् कर्तुम् उद्युक्तः अस्मि। तद् भवान् पूर्वाचार्यान् आलोक्य मदीयम् आराधनं स्वीकुरु। अतएव आचार्यहस्तेन इदम् आराधनं भवते अर्प्यते इत्येव उच्यते। आचार्यं तिरुक्कय्याल तिरुवाराधनं कंडरुळवेणम् इत्येव प्रार्थना। मां पश्यति चेत् भवान् मत्कृते अनुग्रहमेव न करोति, यतोहि अहं तावान् अयोग्यः। अतः मदीयाः ये परं पूर्वाचार्याः वर्तन्ते नाथ यामुन यतिवर प्रभृतयः तान् आलोक्य अयं तत्परम्परायाम् आगच्छति, तच्छिष्य प्रशिष्यादिषु एक अन्यतमः इति कृत्वा मदुपरि अनुग्रहं करोतु इत्येव प्रार्थना विधेया। इति कृत्वा मत्कृते अनुग्रहं करोतु, पूजाम् आराधनं च कर्तुम् अनुमतिं प्रयच्छतु इत्येव प्रार्थना विधेया। मदीय मांस शोणितादि पूर्णम् इदं देहादिकं सर्वथा कलुषितं नवद्वारपुरे देहि इत्युक्त प्रकारेण नवसु द्वारेष्वपि कल्मषाः अपगच्छन्ति। कलुषितमिदं शरीरम् इदं भवतः हेय प्रत्यनीकस्य कल्याणगुणाकरस्य दिव्यमङ्गलविग्रहस्य आराधनार्थं सर्वथा योग्यं नास्ति। यद्यपि नदी तटाकादिषु स्नानादिकं विहितं, तथापि अस्मिन् विद्यमानदोषादिकम् आलोकयामः चेत् नित्यसत्त्वस्वरूपेण विद्यमानस्य परमपुरुषस्य आराधनार्थम् इदं योग्यं न। तथापि पूर्वाचार्यान् आलोक्य तद्हस्ताद्येषः निमित्तो भूत्वा आराधनं करोति इति कृत्वा त्वं स्वीकुरु इत्येव प्रार्थना। तादृशम् उच्चस्तरीयम् अनुसन्धानादिकं भगवद्यामुनाचार्याणां कृपाविशेषादिकं न भवति चेत् वयम् अनुसन्धातुमेव शक्ताः न भवामः। सद्योपि उत्तरदेशे विद्यमानाः सर्वेपि वैष्णवाः, श्रीवैष्णवाः प्रत्येकस्मिन्नपि गृहे प्रतिदिनं स्तोत्ररत्नस्य अनुसन्धानं तु कुर्वन्त्येव। तत् कृत्वैव
भगवन्मन्दिरं प्रविश्य आराधनादिकं कुर्वन्ति। सः क्रमः दक्षिणप्रान्तेऽपि प्रत्येकस्मिन्नपि मन्दिरे आसीत्। कालानुगुणं देशानुगुणं वा कदाचित् तत् किञ्चिदिव क्षीणमभूत्। अद्यापि बहुत्र तु वर्तते एव। अतः आचार्य अम्भोरुहध्यानं तेन कल्मषविनाशः भवति। स्वस्मिन् सर्वथा तादृशरीत्या अधमाधमस्वरूपेण स्वां विचिन्त्य नैच्छानुसन्धानं नीचतमानुसन्धानं कृत्वा स्वस्मिन् विद्यमान पापादीनां कल्मषादीनां एषः अनुसन्धाता उपासकः अपहननं करोति, दूरीकरणं करोति। नैत्यानुसन्धानं स्वस्मिन् विद्यमान पाप अपाकरण हेतुभूतम्। यः दर्शयन्ति अत्र सर्वोत्तराचार्य गुण पौष्कल्य हेतुकां प्रसिद्धिं ये परम उत्तराः आचार्याः वर्तन्ते तेषां सर्वेषाम् अपेक्षयापि एतस्मिन् आचार्ये यामुनाचार्ये गुणाधिक्यस्य सत्त्वात् पुष्कलरूपेण गुणानां विद्यमानत्वात् एते आचार्याः संप्रदाये प्रसिद्धिं गताः। केवलम् अस्मत्सम्प्रदाये इति न, अन्येपि बहवः अन्यान्यसम्प्रदायस्थाः अपि एनं यामुनाचार्यं स्तुवन्ति। यत् पदाम्भोरुहध्यानम् इत्युक्तत्वात् अम्भोरुहमित्युक्तं खलु, कमलम् इत्युक्तं खलु। चरणारविन्दं भोग्यं यथा पुष्पम् अस्मत्कृते भोग्यरूपेण भवति, तथा आचार्यस्य चरणारविन्दम् अस्मत्कृते सर्वथा भोग्यं। तद्भोग्यतमत्वदर्शनार्थमेव तत्र चरणनलिनयोः विषये पादयोः विषये अम्भोरुहशब्दः योजितः। पदाम्भोरुहं, पदमेव अम्भोरुहं, पदमेव कमलं, पदमेव भोग्यभूतं पुष्पम्, अत्यन्तं मृदुतमं पुष्पम्, अत्यन्तं सुन्दरं पुष्पम्, अत्यन्तम् आकर्षकं पुष्पमिदं कमलपुष्पम्। अत्यन्तम् अतिशायितम् ऐश्वर्यादि पौष्कल्यप्रदायकं पुष्पं तत्। नवनवीनरूपेण अस्मासु भावोद्रेकादिकं कारयति तत्पुष्पं, तत्तादृशं पुष्पं कमलपुष्पम्। अतः कमलं यथा भोग्यं तथा आचार्य पादं यद्वर्तते, चरणं यद्वर्तते तत् भोग्यभूतम् इति दर्शयति। भोगः क्रियते चेत् सुखं भवेत् खलु। आचार्यचरणयोः भोगेन अतिशायितसुखप्राप्तिः भवति, यथा पद्मपुष्पस्य भोगेन सुखावाप्तिर्भवति तथा। अतः
वेदान्तदेशिकाः वेङ्कटनाथाचार्याः अस्मत्कृते आचार्यचरणनलिनयोर्विषये चरणारविन्दयोर्विषये पादपद्मयोः विषये विद्यमान भोग्यता अतिशयः यो वर्तते तत् ज्ञापयन्ति। अस्मासु तत्तादृशभावः अंकुरितः भवेत्, अतः उपपादयन्ति। भोग्यत्वप्रतीतेः भक्तिरूपत्वं ध्यानस्य व्यज्यते। भोग्यं तत्र आगतमिति चेत् भोगः तत्र भूत् सुखं भवति, प्रीतिर्जायते। अतः ध्यानम् इत्याकारकं भोग्यभूतं ध्यानं भवेत्, प्रीतिरूपं ध्यानं भवेत्, भक्तिरूपापन्नं ध्यानम्। केवलं ध्यानम् अनुसन्धानं मोक्षाय न भवति, दुःख अपाकरणाय न भवति, वस्तुत्वप्राप्त्यर्थं न भवति। भक्तिरूपापन्नं ध्यानं भवेत्, तत्र भक्तिः भवेत्, प्रीत्यतिशयः भवेत्, अतिशायितप्रीतियुक्तं ध्यानं, तदेव प्रेमपूर्वकमनुध्यानम्। अन्यथा तु ध्यानं तत् शुष्करूपं, बिन्दुमात्रानुसन्धानं, निर्विकारानुसन्धानं, निराकारानुसन्धानं, निर्गुणानुसन्धानम् इत्येवं रूपेण भवति चेत् तत्र प्रेमविशेषः, अतिशायितप्रीतिः, भोग्यता एव न भवति। अतः भक्तिः उपायः, ध्यानम् उपायः, निरंतर अनुसंधानम् उपायः, परन्तु प्रीतिपूर्वकम् अनुध्यानं, भक्तिरूपापन्नं ध्यानं। तत् अम्भोरुहशब्दयोजनेनैव तत् ज्ञायते। पदाम्भोरुहध्यानम् भोग्यरूपेण चरण पादुका तस्य अनुध्यानम्, तेन कल्मषाः ध्वस्ताः भवन्ति। प्रीतिपूर्वकम् अनुध्यानं नास्ति चेत् कल्मष अपाकरणं न भवति। सत्यं खलु? प्रसन्नता एव न भवति तर्हि अप्रसन्नः अस्मासु विद्यमानान् पापान् कथं वा निवर्तयेत्? अतः ध्यानस्य भक्तिरूपत्वं व्यज्यते। सिद्धान्तार्थः अत्र विशदीकृतः। द्रोणाचार्यस्य एकलव्य इव यामुनाचार्यस्य अहमित्यभिप्राणेन ध्यानशब्दः। अहं तदीयध्यानेनैव तदुक्त अर्थानां बोधं प्राप्तवान्। यथा द्रोणाचार्यस्य आचार्यस्य अनुग्रहविशेषः आशीर्वादविशेषः आसीत्, अतः स्वप्रयत्नेनैव केवलं तद्वाग्विलासादिकं तदीयमूर्तिध्यानादिकं तदीय अनुसन्धानादिकं कुर्वन्नेव एषः विद्यायाम् अतिरतमहारथः अभवत्। तथा केवलं तेषां ध्यानं विधाय तदीय वाग् विलासादिकं वारं वारम् अनुसन्धाय
तद्वारा एव यः अर्थविशेषः प्राप्तः तदेव मया अत्र भाष्यरूपेण प्रतिपाद्यते। अतः तद्ध्यानेनैव ध्यानध्वस्तकल्मषः अम्भोरुहस्य तस्य भोग्यरूपेण विद्यमानस्य आचार्यचरण ध्यानं तेन विध्वस्तापकल्मषः विध्वस्तकल्मषः। यद्यपि परमाचार्याणां सन्निधौ उपविश्य किमपि उपदेशादिकं न प्राप्तम् अध्ययनादिकं न कृतं तथापि तदीयवाग्विलासादिकं तच्छिष्याणां द्वारा च तदीयग्रन्थानां कालक्षेपादिकं यावदवाप्तं तदनुसन्धानमेव सततं कुर्वन् एषः भगवद्रामानुजाचार्यः एकलव्यः यथा द्रोणाचार्यस्य परस्तात् अर्थादिकं संगृह्णाति तथा परमाचार्यस्य भावादिकं पूर्णरूपेण अवाप्य स्वकीय कल्मषादिकम् अपाकृत्य लोके प्रसिद्धिं गतः वस्तुत्वं प्राप्तः अस्मि अन्यथा मदीयं वस्तुत्वमेव नास्ति अहमिदानीम् अस्मि इति चेत् तत्कृपा विशेषेणैव अतः तत् स्पष्टयति अत्र इत्यभिप्रायः। सकृत्सन्दर्शनेन प्रायशः कल्मषाणि विध्वस्तानि तन्मूलनिरन्तरस्मरणेन तेषां सवासनोन्मूलनं कृतम् इत्यभिप्रायेण ध्यानविध्वस्त अशेषकल्मषः इत्युक्तम्। सकृत्सन्दर्शनं तु अभूत् वस्तुतः एते तु साक्षात् तस्य दर्शनं न अकुर्वन् ते एव एतस्य रामानुजाचार्यस्य आलोकनं परमया कृपया काञ्चीपुरक्षेत्रे अकुर्वन् अतः दूरतः कृतेन आशीर्वादेनैव एते पूताः अभवन्। सकृत्सन्दर्शनमात्रेणैव कल्मषाणि विध्वस्तानि भवन्ति तावन्माहात्म्यम् आचार्यावलोकनस्य। आचार्यः स्वशिष्यं यथा पिता पुत्रस्य आलोकनं करोति तदपेक्षया दशगुणितक्रमेण आलोक्य तत्कृते सदुपदेशादिकं मार्गदर्शनादिकं केवलम् आशीर्भिः अनुगृह्णाति। अतः तादृश वैभव परिपूर्ण अनुदर्शनेन दर्शनेन सकृदालोकनेनैव कल्मषाणि विध्वस्तानि। अन्तिमकाले चरम विग्रह संदर्शने अपि काले अपि मदीयानि कल्मषाणि विध्वस्तानि।
यतोहि वारं वारं यामुनाचार्य शिष्यरूपाणां स्वगुरुरूपाणां च महापूर्णप्रभृतीनां च महतां संदर्शनेन विशिष्टाद्वैत सिद्धान्ताभिप्रायाः निरन्तरं चिन्तन विषयाः आसन्। निरन्तर चिन्तन विषयत्वं एतेषां परमानुग्रहेणैव खलु अभूत्। येभिः तत्तादृशः अर्थविशेषः महापूर्णप्रभृतिभ्यः उपदेशमकुर्वन् अतः मत्कृते तदर्थोपलब्धिरभूत्। अन्यथा मदीयं चिन्तनं निर्मूलचिन्तनमिति स्यात्। निर्मूलचिन्तनं सनातनचिन्तनं न भवति। समूलचिन्तनमेव सनातनचिन्तनं। पूर्व आचार्यैः सर्वैः यत् अनुसंहितम् अनुसन्धानं निरन्तरम् अनुसन्धानं कृतं तत्तादृशमेव अनुसन्धानम् अस्मत्कृते कार्याय भवति, उत्तरोत्तर अभिवृद्धये भवति, लोककल्याणाय भवति। निर्मूलं चिन्तनमपि कदापि कार्याय न भवति। अतः स्वकीयं चिन्तनं निखिलमपि समूलं मूलमस्ति। एते आचार्याः अस्मत्कृते मार्गदर्शनं कुर्वन्तो वर्तन्ते, अतः एतादृशं चिन्तनादिकम् अस्मन्मनसि विलसति। अतः तेषाम् अनुग्रहविशेषः परमोत्कृष्टः। अतः तन्मूलनिरन्तरस्मरणेन तेषां सवासनोन्मूलनं कृतम्। सवासनं कल्मषानाम् उन्मूलनं, दोषाणाम् उन्मूलनं। मूलचिन्तनमस्ति चेत् सवासनं कल्मषम् उन्मूलितं भवति, निर्गतं भवति। अतः आचार्यचरणाम्भोरुहध्यानेन अनुसन्धानेन भक्तिरूपापन्न अनुसन्धानेन विध्वस्त अशेषकल्मष, अशेष एव नाभूत्, किञ्चिदपि शेषः शिष्टो न भवति, तथा कल्मषः अपगतो भवति। अतः एवं रूपेण अनुसन्धानम् आचार्यैः कृतम्। कल्मषः अपगतः, अतः वस्तुताम् उपयातः। वस्तु अस्ति इति यः वदति तमेव सन् सन् इति कृत्वा सन्तं वदन्ति। यः ब्रह्म अस्ति इति वदति सः अस्ति इति वदति, सन् इति वदति। अतः सन् इति उच्यमानः यो वर्तते, ये वर्तन्ते ते एव सन्तः। अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुः। यः ब्रह्म अस्ति अस्ति इत्येवं रूपेण तद्विषयक अनुचिन्तनं करोति, तमेव लोके विद्यमानाः अपि एषः आचार्यः अपि अस्ति अस्ति इत्येवं रूपेण वदति। एषः आचार्यः अस्ति, स एव परं ब्रह्म वर्तते इति कृत्वा तस्य सन्दर्शनं कारयति, ध्यानोपासनादिकं करोति। अतः सः साधुः अपि लोके प्रसिद्धः भवति। यः नास्ति नास्ति इत्येवं रूपेण उपपादयन् भवति,
तमपि लोके विद्यमानाः नास्ति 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 इति कृत्वा तमपि पूर्णरूपेण विनाशयन्ति। अहं यथा साधवः परं ब्रह्म वर्तते वर्तते इति कृत्वा लोके साधवः प्रसिद्धाः अभवन् विद्यमानाः अभवन् तेषां परम्परापि अनूचानरूपेण वदन्ति खलु पीठाधीश्वराः बहवः सर्वेपि अस्माकं पीठम् एतावद्वर्षकालीनं पुरातनं सनातनम् अस्माकम् आश्रमस्य एतावान् इतिहासो वर्तते अस्माकं पीठस्य एतावद्वर्षकालीनम् इतिहासादिकं वर्तते इति उपपादयन्ति। कथम् अनूचानपरम्परारूपेण गुरुपरम्परायां स च अर्थः स च सिद्धान्तः स च सदाचारः परिरक्षितः। अतः ते साधवः सन्तः ते वर्तन्ते। वयं तु संसारिणः इदानीम् आगत्य निर्गच्छामः, परन्तु परम्परा वर्तते, परम्परा पीठं वर्तते, परम्परारूपेण विद्यमान आश्रमादिकं वर्तते, तत् अस्माकं परिरक्षणं करोति गुरुपरम्परा। परम्परा गुरुभूता बृहत् सा भूयिष्ठा परम्परा सा अस्ति तत्परिरक्षति। अतः अहं वस्तुत्वं प्राप्तवान् वस्तुतामुपयातः। यतोहि पूर्वाचार्याणाम् अनुग्रहेण मदीयाः कल्मषाः अपगताः, अतः अहं सन्नभवम्। ततोप्यग्रेपि यो आयाति सोऽपि एवमेव पूर्वाचार्याणाम् अनुग्रहेण तत्कृत अनुध्यानं तत्कृत आचारविचारादिकं तत्कृतम् अनुसन्धानिकं तत्कृतमेव कालक्षेपादिकं कर्तुम् अग्रे सरति। अतः सोऽपि सन् विद्यमानो भवति। एवं परम्परा इत्याकारिका समायाति। एवम् अहमपि अत्र वस्तुतामुपयातः इति आचार्याः भगवद्रामानुजाचार्याः अनुसन्धानं कुर्वन्ति। अहं वस्तुतामुपयातः इति आश्चर्यगर्भम्। अहं तु एतस्मिन् लोके एकं तुच्छरूपम् अणुरेणुकाष्ठरूपमपि न। पूर्वाचार्याः एतादृशमर्थादिकं प्रकाश्य मद्वारा प्रकाशयितुं मां निमित्तमकुर्वन्, अतः अहं वस्तुत्वं प्राप्तवान्। अहं लोके किञ्चिदिव स्थानादिकमवाप्य प्रकाशमानः अस्मि। नाम पूर्वाचार्याणाम् अनुग्रहविशेषस्य आश्चर्यमिदम्। मदीयं पापादिकम् अनाद्यविद्यासञ्चितपुण्यपापादिकम् आलोकयामि चेत् अहं किमपि न, सर्वदा तुच्छः। तथापि एतेषाम् अनुग्रहविशेषेण वस्तुतामुपयातः इति आश्चर्यगर्भमिदम्। एवम् अनिष्टनिवर्तक इष्टप्रापक उपकारकस्मृतिः। उपकारस्मृतिः अनिष्टं निवृत्तं भवति, इष्टं प्राप्तं भवति। तेषां चरणनलिन अनुग्रहेण विघ्नाः निर्गताः भवन्ति। ग्रन्थपरिसमाप्तिः शीघ्रमेव भवति इव भाति। अतः इष्टं प्राप्तं भवति चेत् अनिष्टं निवृत्तं भवति।
अनिष्टं निवृत्तं भवति चेत् इष्टं प्राप्तं भवति। उभयमपि परस्परम् अनिष्ट निवर्तन इष्ट प्रापण रूप उपकार स्मृति प्रेरित वागादि त्रितय करणकः प्रणामः। कायेन वाचा मनसा त्रितय करणकः प्रमाण नमामि। यामुने यं तं नमामि, वाचापि नमामि इति वदति, मनसापि पूर्णरूपेण न समस्तको भवति। कायेनापि पूर्णरूपेण, शरीरेणापि अंजलिबन्धं कृत्वा प्रणामं करोति। साञ्जलिबन्धं प्रणामः। उपकारस्मरणं यावत् भवति तावदधिकादधिक प्रणामादिकं भवति। शरीरमपि संयुक्तं भवति, मनः अपि संयुक्तं भवति। तावानुपकारस्मृतिः खलु आचार्यविषये, यामुनाचार्यविषये। अस्तु, आचार्यविषये तेषां कृतज्ञता प्रदर्शनं भवतु। नाम प्रदर्शनं लेखनं किमर्थमिति चेत् शिष्यशिक्षार्थम्। अस्मदाचार्यैः रामानुजाचार्यैः स्वाचार्यस्य एवं रूपेण आराधनादिकं कृतम्, अतः अस्माभिरपि अस्मदाचार्यादीनां विषये एवमेव भाव्यम्, एवमेव अनुसन्धानं कर्तव्यम् इत्याकारकः भावः अस्मासु अपि विकसितः भवेत्। अतः शिष्याणां शिक्षा, शिष्यशिक्षा तदर्थं ग्रन्थे निवेशितः। यत्पदाम्भोरुहध्यानविध्वस्ता शेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्। आचार्यस्य वन्दनं कृत्वा लेखनं कर्तुं शक्यते स्म। लेखनं एतदर्थं कृतम्। एवं लेखनं कृतम्, अत एव अस्माभिरपि अवगतम् इदानीम् आचार्यवन्दनेनैव सर्वं सेत्स्यति। यतोहि एतद् ग्रन्थः, महान् ग्रन्थः, गीताभाष्यस्य रचनं, तदपि स्वसिद्धान्तस्य पूर्णरूपेण प्रतिपादन पुरस्सरं कर्तव्यं। तत्तादृशस्य ग्रन्थस्य आरम्भे केवलम् आचार्यवन्दनं कृत्वा आरम्भं करोति चेत् आचार्यः देवापेक्षयापि उत्कृष्टः इत्याकारकः भावातिशयविशेषः अस्मासु विलसितः भवेत्। इत्याकारक अर्थानुसन्धानमपि अस्मासु कारयितुमेव एते एवं रूपेण आचार्यवन्दनं कृत्वा तस्य रेखोपरेखा विन्यासरूपेण लेखनमपि कुर्वन्ति, निवेशनमपि कुर्वन्ति। तेन स्वाचार्यवत् तदाचार्यपरम्परायाः अपि भजनम् अत्यादरेण करणीयमिति शिक्षितम्। स्वाचार्यवत् केवलम् आचार्यस्य, परमाचार्यस्य वन्दनं कृतम्। परमाचार्यस्य वन्दनं क्रियते चेत् आचार्यः अपि सन्तुष्टो भवति। सम्प्रदाये अस्ति, आचार्यप्राचार्ययोः उभयोः सहैव एकधा सन्निधौ कस्य प्रथमं वन्दनं कर्तव्यम् इत्येवं रूपेण शङ्कायां सत्यां प्रथमं परमाचार्यस्य वन्दनं कर्तव्यं। स्वाचार्यस्य वन्दनं न क्रियते चेदपि चलति। परमाचार्यस्य वन्दनेन स्वाचार्योऽपि सन्तुष्टो भवति। अतः अस्माभिः अस्मदाचार्यपरम्परा एव सर्वदा ध्यातव्या। इत्याकारिका शिक्षापि अस्मत्कृते अनुगृहीता भवति। इदानीमपि श्रीवैष्णवसम्प्रदाये बहुत्र
आचार्यपीठादिषु स्वाचार्यपरम्परावन्दनस्य महिमातिशयः अत्यधिकः। तत्कृत्वैव सर्वम् अग्रिमं निखिलं। तन्नास्ति चेत् अन्यत् किमपि नास्ति। अन्यत् किमपि कदाचित् न क्रियते चेदपि भवितुमर्हति। आचार्यपरम्परावन्दनं तु भवेदेव। कदाचित् नित्यानुसन्धानादिषु भगवद्दिव्यमङ्गलविग्रहवर्णनपुरस्सरं विद्यमानप्रबन्धानुसन्धानं न भवति चेदपि तत्तनियन् रूपेण विद्यमानस्य प्रार्थनाश्लोकस्य आचार्यवन्दनस्य परम्परावन्दनस्य करणेनैव अनुसन्धानं कृतमिव भवति। तत्तु परित्यक्तुं न शक्यते। न्यूनान्यूनं तनियन् वा वदतु इत्येव वयं वारं वारं निगदामः। प्रबन्धपरिपठनकालः यदा न भवति तदानीमपि तनियन् अनुसन्धानं तु कर्तव्यमेव। नाम आचार्यपरम्परानुसन्धानं तु कर्तव्यमेव। तैः तादृशैः आचार्यैः तत्तत् प्रबन्ध अनुभवः यथा कृतः तत्कृतज्ञतारूपेण अनुसन्धानेनैव तदीयवैभवः माहात्म्यम् अस्मन् मनसि विलसितं भवति। अतः तत्तु कथमपि न तिरस्करणीयम्। अतः तत्तु अत्यादरेण करणीयम् इत्यपि शिक्षितं भवति। तथा च श्रूयते स च आचार्यवंशो ज्ञेयः। आचार्याणां वंशः ज्ञेयः भगवतः असौ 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 इति। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्ताम् अस्मद्गुरुसमारम्भां यतिशेखरमध्यमां लक्ष्मीवल्लभपर्यन्ताम् आरोहणक्रमेण अवरोहणक्रमेण च प्रत्यहम् अहर्निशं सायं प्रातः आचार्यपरम्परायास्तु वन्दनं तु कर्तव्यमेव। भगवतः परमपुरुषादारभ्य असौ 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 इति आचार्याः अस्माभिः वन्दनीयाः। आचार्याः अस्माभिः गुरवः अस्माभिः सततम् अनुसन्धेयाः। अतः तत्परम्परा नास्ति चेत्, आचार्यपरम्परा नास्ति चेत्, गुरुः नास्ति चेत् अस्मत्कृते वस्तुत्वमेव नास्ति। लोके अहं किञ्चित् इत्येवं रूपेणापि अहं कश्चित् इत्येवं रूपेणापि वक्तुम् अवकाशो न भवति। कश्चित् चेत् पुंस्त्वम् आगच्छति, किञ्चिदपि न। सामान्यम् अचेतनम् अनुरूपं वस्तु अपि अहं न भवितुमर्हामि। तत्कृपा अस्ति चेदेव भवति। अतः वस्तुतामुपयातोऽहम्, वस्तुतामुपयातः इति आश्चर्येण यदि अन्यथा मदीयं वस्तुत्वमेव नास्ति खलु इति साश्चर्यं एते अनुसन्धानं कुर्वन्ति। वयमपि वारं वारं यत्पदाम्भोरुहध्यान इत्येवं रूपेण तु वदामः, परन्तु एतावान् भावविशेषः अस्मिन् श्लोके गर्भितः इति तु वेदान्तदेशिकानां एतेषां वेङ्कटनाथाचार्याणां कृपाविशेषेणैव भवति। तैरुक्तत्वात् एतावत् वयम् अनुसन्धातुम् इदानीं प्रयत्नं कुर्मः। एतादृश अनुसन्धानविशेषः पूर्वाचार्येषु सर्वेष्वपि वर्तते इत्याकारकः अंशः अपि अस्मत्कृते एतेषां परमानुग्रहेण उपलब्धः।
यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्। तदग्रे श्रियः पतिः निखिलहेयप्रत्यनीककल्याणैकतानः इत्यादि ग्रन्थः तदग्रिमे वर्गे आलोकयामः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमते रामानुजाय नमः।